अभिनम्य तन्मूर्ति शोधदाभिषेक विधिं करेसि। अथ पौराणिक देववंदनायाम पूर्वाचार्य गण सकल क्षार्थम भाव पूजा वंदनस्तव समेतम श्री पंच महागुरुभक्ति पुरस्सर काय सर्गम कुर्वे। हम सभी लोग 9 बार नमोकार कर स्नापयन्ति पुरभूत मुखादयष्टा सद्भाव लब्धि समय आदि निमित्त योगा तथैव मुज्ज्वल दिया कुसुमं छिपामि दिव्य पुष्पांजलि छिपामि। आपके पास पांडुकशिला बनी है, उस पर श्रीकार लिखना है। विशदाक्षतोदयी श्री प्रस्तरे पूर्ण शशांक कल्पई श्रीवर्त के चंद्रमसीति वार्तां सत्यापयन्ती श्रियां लिखामि। ओम ह्रीं अर्हं श्रीकार लेखनम करोमि। पावनं पूर्ण कारणं स्थापयामि परम पीठं जिनस्नाये भक्तिता। ओम ह्रीं परम पीठ स्थापनं करोमि। भैया वहां से ठीक हो बैठे रहो। ताल ध्वजा तप निवारक भूषिताग्रे वर्धस नंद जय पाठ पदाभिलेभे भवन्त महं श्रयामि। वृष्वादिषु वीरान्ता जन्माप्तौ जिनचर्चितान् स्थापयाम्यभिषेकाय भक्त्या पीठे महोत्सव। ओम ह्रीं श्री धर्मनाथ भवन पांडुकशिला पीठे सिंहासने तिष्ठ तिष्ठ तिष्ठ। लेके आते जाएं भगवान को। मुकुट वाले सभी लोग एक एक। अभी यहाँ वाली प्रतिमाएं दो, बाहर वाली। हाँ हाँ सीधा आने दो, हाँ आने दो सामने, हाँ बस, हाँ आने दो आने दो। ये सबसे आपके सामने बिल्कुल आगे, नीचे रखो, नीचे ऊपर नहीं करो हाथ, सिर पर तक नहीं, प्रतिमाएं नीचे करो, नीचे करो प्रतिमाएं, नीचे करके लाओ। ऊपर मत उठाओ प्रतिमा को, सीने से ऊपर मत। बोलो देवाधिदेव 1008 श्री शांतिनाथ भगवान की, देवाधिदेव 1008 श्री कुंथुनाथ भगवान की जय, देवाधिदेव 1008 श्री अरनाथ भगवान की जय। हो गए विराजमान सभी भगवान। हम सब मिलकर हाथ जोड़ करके नमोस्तु करते हैं। हे भगवान नमोस्तु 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 भगवान। चलिए सुरेंद्र क्षीराब्धिवारे भेर पोरय दुग्ध कुंभा तास्याम द्रसा। अरे मुकुट पहनाओ इनको। हाँ। हर्य विधौ सुरेंद्र क्षीराब्धिवारे भेर पोरय दुग्ध कुंभम तास्याम दृशानिव विभाव यथार्ण ईयान संस्थापये कुसुम चंदन भूषिताग्रान सात कुंभे कुंभोधान क्षीराब्धिस्तो पूरितान स्थापयामि जिन स्नाने चंदनादि सुचर्चितान। ओम ह्रीं चतुष्कोणेषु चतुष्कलश स्थापनम करोमि। अर्घ ले लीजिएगा, अर्घ लो अर्घ। आनंद निर्भर सुर परमाधिगानै वादित्र पुर जय शब्द कला प्रशस्तै उद्गीयमान जगति पति कीर्ति बेनाम पीठस्थलें वसुविधार चरयोलसामि। ओ वृषपिताय जिनाय अर्घम निर्पामति स्वाहा। साथ उन समस्त परिवारों के लिए शुभकामना जिनके परिवार में किसी भी प्रकार की कोई भी व्याधि हो, कोई भी रोगी हो, उन समस्त लोगों के लिए भावना प्रेषित करता हूं कि सभी लोग स्वस्थ हों। आज जिनका जन्मदिन है उनके लिए बहुत बहुत शुभकामना, जिनकी शादी की सालगिरह है उस परिवार के लिए भी बहुत सारी शुभकामना, और समस्त परिवारों में मैत्री भाव बना रहे, एकता बनी रहे, परिवार का प्रत्येक सदस्य निरोगी रहे। इन्हीं भावना के साथ ज्ञानोदय तीर्थ पर प्रतिदिन महाशांति धारा करने का सौभाग्य जो इन्हें प्राप्त होता है हमारे श्रावक श्रेष्ठ श्रीमान सुभाष जी, श्रीमती सरोज, रेणु, अंजलि, आरती, आरव, कुमम, कमल, सचदेवा, सानवी, आदित्य वर्धन परिवार सोनीपत, पूरे परिवार की शुभकामना। और आज जिन्होंने मोक्ष कल्याणक पर प्रथम शांति धारा 1008 कलशों से करने का सौभाग्य प्राप्त किया है। ऐसे श्रावक श्रेष्ठ श्री मंगतूराम जी, श्रीमती बिमला देवी जी, पारस, अलका, ताराचंद जी, तरुण, प्रियंका, सुरेश चंद जी, उर्मिला, अभिषेक, आंचल, अद्भुत, नरेश, बीना, अंशुल, श्रेया, राजेंद्र, राहुल, सुरभि, रौनक, वंदना, अशोक, मनीषा, पुलकित, मोहित, तनिष, एसनी, परुणी, ईशिता, समस्त परिवार, जयंती परिवार, पूरे परिवार बहुत बहुत मंगल भावना और शुभकामना। श्रावक श्रेष्ठ श्रीमान कबरीलाल जी, महावीर प्रसाद जी जैन, समस्त परिवार श्रीमान अशोक जी, श्रीमती सुशीला जी, सुरेश जी, श्रीमती शांता जी, बिमल जी, श्रीमती तारिका जी, विनीत जी, सुचि जी, विकास जी, श्रद्धा जी, विनय जी, ईशा जी, विवेक, ऋषभ आदि, विमान, अरहन, वान्या, पाटनी परिवार, किशन are के मारवाड़ परिवार, पूरे परिवार की शुभकामना। यहाँ उपस्थित लोगों में सर्वप्रथम मूल नायक भगवान पर प्रथम कलश करने का सौभाग्य प्राप्त कर रहे हैं श्रेष्ठ श्रीमान जिनेन्द्र प्रकाश जैन, श्रीमती मालती जैन, सिद्धार्थ जैन, श्रीमती पारुल जैन। बहुत बहुत शुभकामना समस्त कार्य में सफलता के लिए, समस्त कार्य में विशेष सफलता हो इन भावना के साथ। वंश वृद्धि हेतु पारस जी, मनीषा जी, रोजी जी, सोनिया जी, आशी जी, समस्त परिवार देहरादून, पूरे परिवार बहुत बहुत मंगल भावना और शुभकामना। श्रेष्ठ श्रीमान राजेंद्र कुमार जैन, श्रीमती कामनी जैन, सौरभ जैन, रुचि जैन, संस्कृता जैन, वरुष्का जैन, स्वाति जैन, सुश्रुत जैन, वर्षा जैन, प्रतीक जैन, सुब्रत जैन, सुक्रत जैन, याना जैन, राहुल, शिल्पी, राजकुमारी, समस्त परिवार, वर्षा मेडिकल परिवार, सागर, पूरे परिवार बहुत बहुत शुभकामना मंगल भावना। श्रेष्ठ श्रीमान विनोद कुमार जी जैन, श्रीमती सुलेखा जी जैन, अभिषेक जी जैन, समस्त परिवार है, रोहित सोनम जी जैन, पूरा परिवार महुरानीपुर झांसी वाले, पूरे परिवार को बहुत बहुत मंगल भावना और शुभकामना प्रेषित करता हूं। साथ ही साथ यश विजय जी जैन, उषा जी जैन, गौरव, मेघा, कविता, सौरभ, चारवी जैन, दिल्ली निवासना, यश विजय जी परिवार के लिए भी बहुत बहुत मंगल भावना और शुभकामना प्रेषित करता हूँ। समस्त पर्यावरण सुख शांति समृद्धि हो, इन्हीं भावना के साथ आगे अब अभिषेक की क्रिया और जो लोगों ने जिन्होंने गत्वापि भक्ति वशदा परमादिदेव त्वं कल्मष गणोन् मथनाय देव शुद्धोदके रभिनयामि महाभिषेकम्। ओम ह्रीं श्रीं क्लीं ऐं अर्हं वं मं हं सं तं पं बं बं मं मं हं हं सं सं तं तं पं पं झं झं झीं झीं छीं छीं द्रां द्रां द्रीं द्रीं द्रावय द्रावय नमोरते भगवते श्रीमते पवित्र तलजलवंचति स्वाहा। तीर्थोत्तम भवै नीरै क्षीरवादिरूपकै स्नप्यामि सुजन्माप्तान् सर्वार्थ सिद्धितान्। ओम ह्रीं श्री विश्वादि वीरांतान् जलन स्नापमिति स्वाहा। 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 सकल भुवननाथम तव जनेन्द्रम सुरेन्द्रै रविस्माप्तम स्नातकम स्नाप्यहम यद विस्वारा बिंदुरेव प्रधात भुक्त सन्मुक्ति लक्ष्मी। ओम ह्रीं श्री विश्वादि वीरांतान् जलन स्नापमिति स्वाहा। ओम ह्रीं श्री विश्वादि वीरांतान् जलन स्नापमिति स्वाहा। ओम ह्रीं श्री विश्वादि वीरांतान् जलन स्नापमिति स्वाहा। तीनों भाई ऊपर वाले आदि वीरांतान् जलन स्नापमिति स्वाहा। ओम ह्रीं श्री विश्वादि वीरांतान् जलन स्नापमिति स्वाहा। ओम ह्रीं श्री विश्वादि वीरांतान् जलन स्नापमिति स्वाहा। ओम ह्रीं श्री विश्वादि वीरांतान् जलन स्नापमिति। जल्दी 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 चलते चलें। एक सेकंड में एक प्रतिमा, एक सेकंड, बस एक सेकंड में। ओम ह्रीं श्री विश्वादि वीरांतान् जलन स्नापमिति स्वाहा। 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 ओम ह्रीं श्री विश्वादि वीरांतान् जलन। आप लोग अभिषेक करते रहिएगा धीरे धीरे, मैं ऊपर कलश प्रारंभ करा रहा हूं। बस हो गए आप लोग, बस चलो छोटे कलश उठाओ भाई। ह्रीं सुंदर शरीर विशेषण युक्त श्री मुनिश्वतनाथ जिनेन्द्राय नमः। जल निस्वामेति स्वाहा। ओम ह्रीं अरम श्रीमान विशेषण युक्त श्री मुनिश्वतनाथ जिनेन्द्राय नमः। जल निस्वामेति स्वाहा। ओम ह्रीं अरम स्वयंभू विशेषण युक्त श्री मुनिश्वतनाथ जिनेन्द्राय जल नमः। निस्वामेति स्वाहा। ओम ह्रीं वृषभ विशेषण युक्त श्री मुनिश्वतनाथ जिनेन्द्राय जल नमः। निस्वामेति स्वाहा। ओम ह्रीं संभव विशेषण युक्त श्री मुनिश्वतनाथ जिनेन्द्राय जल नमः। निस्वामेति स्वाहा। ओम ह्रीं शंभु विशेषण युक्त श्री मुनिश्वतनाथ जिनेन्द्राय जल नमः। निस्वामेति स्वाहा। ओम ह्रीं आत्मभू विशेषण युक्त श्री मुनिश्वतनाथ जिनेन्द्राय जल नमः। निस्वामेति स्वाहा। ओम ह्रीं स्वयंप्रभ विशेषण युक्त श्री मुनिश्वतनाथ जिनेन्द्राय जल नमः। निस्वामेति स्वाहा। ओम ह्रीं प्रभु विशेषण युक्त श्री मुनिश्वतनाथ जिनेन्द्राय नमः। जल निस्वामेति ओम स्वाहा। ह्रीं भोक्ता विशेषण युक्त श्री मुनिश्वतनाथ जिनेन्द्राय नमः। जल निस्वामेति ओम ह्रीं स्वाहा। विष्णुभू विशेषण युक्त श्री मुनिश्वतनाथ जिनेन्द्राय नमः। जल निस्वामेति ओम ह्रीं स्वाहा। बलभू विशेषण युक्त श्री मुनिश्वतनाथ जिनेन्द्राय नमः। जल निस्वामेति ओम ह्रीं स्वाहा। विश्वात्मा विशेषण युक्त श्री मुनिश्वतनाथ जिनेन्द्राय नमः। जल निस्वामेति ओम स्वाहा। ह्रीं विश्व चक्षु विशेषण युक्त श्री मुनिश्वतनाथ जिनेन्द्राय जल नमः। निस्वामेति स्वाहा। ओम ह्रीं अक्षर विशेषण युक्त श्री मुनिश्वतनाथ जिनेन्द्राय जल नमः। निस्वामेति स्वाहा। ओम ह्रीं विश्वविद विशेषण युक्त श्री मुनिश्वतनाथ जिनेन्द्राय जल निस्वामेति नमः। स्वाहा। ओम ह्रीं विश्वविद्येश विशेषण युक्त श्री मुनिश्वतनाथ जिनेन्द्राय जल निस्वामेति नमः। स्वाहा। ओम ह्रीं विश्वयोनि विशेषण युक्त श्री मुनिश्वतनाथ जिनेन्द्राय जल निस्वामेति नमः। स्वाहा। ओम ह्रीं अनस्वर विशेषण युक्त श्री मुनिश्वतनाथ जिनेन्द्राय जल निस्वामेति नमः। स्वाहा। ओम ह्रीं विश्वदर्शवा विशेषण युक्त श्री मुनिश्वतनाथ जल जिनेन्द्राय निस्वामेति नमः। स्वाहा। ओम ह्रीं विभु विशेषण युक्त श्री मुनिश्वतनाथ जिनेन्द्राय जल निस्वामेति नमः। स्वाहा। ओम ह्रीं धाता विशेषण युक्त श्री मुनिश्वतनाथ जिनेन्द्राय जल निस्वामेति नमः। स्वाहा। ओम ह्रीं विश्वेश विशेषण युक्त श्री मुनिश्वतनाथ जिनेन्द्राय नमः। जल निस्वामेति ओम ह्रीं स्वाहा। विश्वलोचन विशेषण युक्त श्री मुनिश्वतनाथ जिनेन्द्राय जल नमः। निस्वामेति ओम स्वाहा। ह्रीं विश्वव्यापी विशेषण युक्त श्री मुनिश्वतनाथ जिनेन्द्राय नमः। जल निस्वामेति ओम ह्रीं स्वाहा। विधि विशेषण युक्त श्री मुनिश्वतनाथ जिनेन्द्राय जल नमः। निस्वामेति ओम स्वाहा। ह्रीं वेदा विशेषण युक्त श्री मुनिश्वतनाथ जिनेन्द्राय जल नमः। निस्वामेति स्वाहा। ओम ह्रीं शाश्वत विशेषण युक्त श्री मुनिश्वतनाथ जल जिनेन्द्राय निस्वामेति नमः। स्वाहा। ओम ह्रीं विश्वतो मुख विशेषण युक्त श्री मुनिश्वतनाथ जल जिनेन्द्राय निस्वामेति नमः। स्वाहा। ओम ह्रीं विश्वकर्मा विशेषण युक्त श्री मुनिश्वतनाथ जल जिनेन्द्राय निस्वामेति नमः। स्वाहा। ओम ह्रीं जगज्ज्येष्ठ विशेषण युक्त श्री मुनिश्वतनाथ जल जिनेन्द्राय निस्वामेति नमः। स्वाहा। ओम ह्रीं विश्वमूर्ति विशेषण युक्त श्री मुनिश्वतनाथ जल जिनेन्द्राय नमः। निस्वामेति स्वाहा। ओम ह्रीं अरहम विशेषण युक्त श्री मुनिश्वतनाथ जिनेन्द्राय जल नमः। निस्वामेति स्वाहा। ओम ह्रीं अरहम विश्वद्रक विशेषण युक्त श्री मुनिश्वतनाथ जिनेन्द्राय जल नमः। निस्वामेति स्वाहा। ओम ह्रीं विश्वभूतेश विशेषण युक्त श्री मुनिश्वतनाथ जल जिनेन्द्राय नमः। निस्वामेति स्वाहा। ओम ह्रीं विश्वज्योति विशेषण युक्त श्री मुनिश्वतनाथ जिनेन्द्राय जल नमः। निस्वामेति स्वाहा। ओम ह्रीं अनीश्वर विशेषण युक्त श्री मुनिश्वतनाथ जिनेन्द्राय जल नमः। निस्वामेति स्वाहा। ओम ह्रीं जिन विशेषण युक्त श्री मुनिश्वतनाथ जिनेन्द्राय नमः। जल निस्वामेति ओम ह्रीं स्वाहा। जिष्णु विशेषण युक्त श्री मुनिश्वतनाथ जिनेन्द्राय नमः। जल निस्वामेति ओम ह्रीं स्वाहा। आयात्मा विशेषण युक्त श्री मुनिश्वतनाथ जिनेन्द्राय जल नमः। निस्वामेति ओम स्वाहा। ह्रीं सुरीश विशेषण युक्त श्री मुनिश्वतनाथ जिनेन्द्राय जल नमः। निस्वामेति स्वाहा। ओम ह्रीं जगतपति विशेषण युक्त श्री मुनिश्वतनाथ जिनेन्द्राय जल नमः। निस्वामेति स्वाहा। ओम ह्रीं अनंतजित विशेषण युक्त श्री मुनिश्वतनाथ जिनेन्द्राय जल नमः। निस्वामेति स्वाहा। ओम ह्रीं अचिंतात्मा विशेषण युक्त श्री मुनिश्वतनाथ जिनेन्द्राय जल नमः। निस्वामेति स्वाहा। ओम ह्रीं भव्य बंधु विशेषण युक्त श्री मुनिश्वतनाथ जिनेन्द्राय जल निस्वामेति नमः। स्वाहा। ओम ह्रीं मंधन विशेषण युक्त श्री मुनिश्वतनाथ जिनेन्द्राय जल नमः। निस्वामेति स्वाहा। ओम ह्रीं युगादि पुरुष विशेषण युक्त श्री मुनिश्वतनाथ जिनेन्द्राय जल नमः। निस्वामेति स्वाहा। ओम ह्रीं ब्रह्मा विशेषण युक्त श्री मुनिश्वतनाथ जिनेन्द्राय नमः। जल निस्वामेति स्वाहा। पंच ब्रह्ममय विशेषण युक्त श्री मुनिश्वतनाथ जिनेन्द्राय जल निस्वामेति नमः। स्वाहा। ओम ह्रीं शिव विशेषण युक्त श्री मुनिश्वतनाथ जिनेन्द्राय जल नमः। निस्वामेति स्वाहा। ओम ह्रीं पर विशेषण युक्त श्री मुनिश्वतनाथ जिनेन्द्राय जल नमः। निस्वामेति ओम स्वाहा। ह्रीं परतर विशेषण युक्त श्री मुनिश्वतनाथ जिनेन्द्राय जल नमः। निस्वामेति स्वाहा। ओम ह्रीं सूक्ष्म विशेषण युक्त श्री मुनिश्वतनाथ जिनेन्द्राय जल नमः। निस्वामेति स्वाहा। ओम ह्रीं परमेष्टि विशेषण युक्त श्री मुनिश्वतनाथ जिनेन्द्राय जल नमः। निस्वामेति स्वाहा। ओम ह्रीं सनातन विशेषण युक्त श्री मुनिश्वतनाथ जिनेन्द्राय जल नमः। निस्वामेति स्वाहा। ओम ह्रीं सेवन ज्योति विशेषण युक्त श्री मुनिश्वतनाथ जिनेन्द्राय जल निस्वामेति नमः। स्वाहा। ओम ह्रीं अज विशेषण युक्त श्री मुनिश्वतनाथ जिनेन्द्राय जल नमः। निस्वामेति स्वाहा। ओम ह्रीं अंजनमा विशेषण युक्त श्री मुनिश्वतनाथ जिनेन्द्राय जल नमः। निस्वामेति स्वाहा। ओम ह्रीं ब्रह्म योनि विशेषण युक्त श्री मुनिश्वतनाथ जिनेन्द्राय जल नमः। निस्वामेति स्वाहा। ओम ह्रीं अयोनिज विशेषण युक्त श्री मुनिश्वतनाथ जिनेन्द्राय जल नमः। निस्वामेति स्वाहा। ओम ह्रीं मोहारी विजय विशेषण युक्त श्री मुनिश्वतनाथ जिनेन्द्राय जल निस्वामेति नमः। स्वाहा। ओम ह्रीं जेता विशेषण युक्त श्री मुनिश्वतनाथ जिनेन्द्राय जल नमः। निस्वामेति स्वाहा। ओम ह्रीं धर्म चक्री विशेषण युक्त श्री मुनिश्वतनाथ जिनेन्द्राय जल निस्वामेति नमः। स्वाहा। ओम ह्रीं दयाध्वज विशेषण युक्त श्री मुनिश्वतनाथ जिनेन्द्राय जल नमः। निस्वामेति स्वाहा। ओम ह्रीं प्रशांतारी विशेषण युक्त श्री मुनिश्वतनाथ जिनेन्द्राय जल नमः। निस्वामेति स्वाहा। ओम ह्रीं अंतरात्मा विशेषण युक्त श्री मुनिश्वतनाथ जिनेन्द्राय नमः। जल निस्वामेति ओम स्वाहा। ह्रीं योगी विशेषण युक्त श्री मुनिश्वतनाथ जिनेन्द्राय नमः। जल निस्वामेति ओम स्वाहा। ह्रीं योगासुरचित विशेषण युक्त श्री मुनिश्वतनाथ जिनेन्द्राय जल नमः। निस्वामेति स्वाहा। ओम ह्रीं ब्रह्मविद विशेषण युक्त श्री मुनिश्वतनाथ जिनेन्द्राय जल नमः। निस्वामेति स्वाहा। ओम ह्रीं मृतज्ञ विशेषण युक्त श्री मुनिश्वतनाथ जिनेन्द्राय जल नमः। निस्वामेति स्वाहा। ओम ह्रीं ब्रह्मोदित विशेषण युक्त श्री मुनिश्वतनाथ जिनेन्द्राय जल नमः। निस्वामेति स्वाहा। ओम ह्रीं अतीश्वर विशेषण युक्त श्री मुनिश्वतनाथ जिनेन्द्राय जल नमः। निस्वामेति स्वाहा। ओम ह्रीं सिद्ध विशेषण युक्त श्री मुनिश्वतनाथ जिनेन्द्राय नमः। जल निस्वामेति ओम ह्रीं स्वाहा। बुद्ध विशेषण युक्त श्री मुनिश्वतनाथ जिनेन्द्राय नमः। जल निस्वामेति ओम ह्रीं स्वाहा। भूतात्मा विशेषण युक्त श्री मुनिश्वतनाथ जिनेन्द्राय जल नमः। निस्वामेति स्वाहा। ओम ह्रीं सिद्धार्थ विशेषण युक्त श्री मुनिश्वतनाथ जिनेन्द्राय जल नमः। निस्वामेति स्वाहा। ओम ह्रीं सिद्ध शासन विशेषण युक्त श्री मुनिश्वतनाथ जिनेन्द्राय जल नमः। निस्वामेति स्वाहा। ओम ह्रीं सिद्ध विशेषण युक्त श्री मुनिश्वतनाथ जिनेन्द्राय जल नमः। निस्वामेति स्वाहा। ओम ह्रीं सिद्धांत विद विशेषण युक्त श्री मुनिश्वतनाथ जिनेन्द्राय जल नमः। निस्वामेति स्वाहा। ओम ह्रीं ध्येय विशेषण युक्त श्री मुनिश्वतनाथ जिनेन्द्राय जल नमः। निस्वामेति ओम ह्रीं स्वाहा। सिद्ध साध विशेषण युक्त श्री मुनिश्वतनाथ जिनेन्द्राय जल नमः। निस्वामेति स्वाहा। ओम ह्रीं जगद्विद विशेषण युक्त श्री मुनिश्वतनाथ जिनेन्द्राय जल नमः। निस्वामेति स्वाहा। ओम ह्रीं सहिष्णु विशेषण युक्त श्री मुनिश्वतनाथ जिनेन्द्राय जल नमः। निस्वामेति स्वाहा। ओम ह्रीं अच्युत विशेषण युक्त श्री मुनिश्वतनाथ जिनेन्द्राय जल नमः। निस्वामेति स्वाहा। ओम ह्रीं अनंत विशेषण युक्त श्री मुनिश्वतनाथ जिनेन्द्राय नमः। जल निस्वामेति ओम ह्रीं स्वाहा। प्रभृष्ण विशेषण युक्त श्री मुनिश्वतनाथ जिनेन्द्राय नमः। जल निस्वामेति ओम ह्रीं स्वाहा। बोधभव विशेषण युक्त श्री मुनिश्वतनाथ जिनेन्द्राय नमः। जल निस्वामेति ओम ह्रीं स्वाहा। प्रभूषण विशेषण युक्त श्री मुनिश्वतनाथ जिनेन्द्राय जल नमः। निस्वामेति स्वाहा। ओम ह्रीं अजर विशेषण युक्त श्री मुनिश्वतनाथ जिनेन्द्राय जल नमः। निस्वामेति ओम ह्रीं स्वाहा। अजरय विशेषण युक्त श्री मुनिश्वतनाथ जिनेन्द्राय नमः। जल निस्वामेति ओम ह्रीं स्वाहा। विशिष्णु विशेषण युक्त श्री मुनिश्वतनाथ जिनेन्द्राय जल नमः। निस्वामेति स्वाहा। ओम ह्रीं धीश्वर विशेषण युक्त श्री मुनिश्वतनाथ जिनेन्द्राय जल नमः। निस्वामेति स्वाहा। ओम ह्रीं अभय विशेषण श्री मनुष्यनाथ जनेन्द्राय नमः। जलन शुभांति ओम ह्रीं स्वाहा। विभाविषो विशेषण श्री मनुष्यनाथ जनेन्द्राय जलन नमः। शुभांति स्वाहा। ओम ह्रीं असंभूषण विशेषण श्री मनुष्यनाथ जनेन्द्राय जलन नमः। शुभांति स्वाहा। ओम ह्रीं स्वयंभू विशेषण श्री मनुष्यनाथ जनेन्द्राय जलन नमः। शुभांति स्वाहा। ओम ह्रीं पुरातन विशेषण श्री मनुष्यनाथ जनेन्द्राय जलन नमः। शुभांति स्वाहा। ओम ह्रीं परमात्मा विशेषण श्री मनुष्यनाथ जनेन्द्राय जलन नमः। शुभांति स्वाहा। ओम ह्रीं परम ज्योति विशेषण श्री मनुष्यनाथ जनेन्द्राय जलन शुभांति स्वाहा। नमः। ओम ह्रीं जगेश्वर विशेषण श्री मनुष्यनाथ जनेन्द्राय जलन शुभांति नमः। स्वाहा। ओम ह्रीं जगत परमेश्वर विशेषण श्री मनुष्यनाथ जनेन्द्राय जलन नमः। शुभांति स्वाहा। ओम ह्रीं अमरम दिव्य भाषापति विशेषण श्री मनुष्यनाथ जनेन्द्राय जलन नमः। शुभांति स्वाहा। ओम ह्रीं दिव्य विशेषण श्री मनुष्यनाथ जनेन्द्राय जलन नमः। शुभांति स्वाहा। ओम ह्रीं अमरम पूतवाग विशेषण श्री मनुष्यनाथ जनेन्द्राय जलन नमः। शुभांति स्वाहा। ओम ह्रीं पूत शासन विशेषण श्री मनुष्यनाथ जनेन्द्राय नमः। जलन शुभांति ओम ह्रीं स्वाहा। पूतात्मा विशेषण श्री मनुष्यनाथ जनेन्द्राय नमः। जलन शुभांति ओम ह्रीं स्वाहा। परम ज्योति विशेषण श्री मनुष्यनाथ जनेन्द्राय नमः। जलन शुभांति ओम ह्रीं स्वाहा। धर्माध्यक्ष विशेषण श्री मनुष्यनाथ जनेन्द्राय नमः। जलन शुभांति ओम ह्रीं स्वाहा। धमीश्वर विशेषण श्री मनुष्यनाथ जनेन्द्राय नमः। जलन शुभांति स्वाहा। आपस में बदल लो। श्री मनुष्यनाथ जनेन्द्राय जलन नमः। शुभांति स्वाहा। ओम ह्रीं अर्जा विशेषण श्री मनुष्यनाथ जनेन्द्राय जलन नमः। शुभांति स्वाहा। ओम ह्रीं अर्हन विशेषण श्री मनुष्यनाथ जनेन्द्राय जलन नमः। शुभांति स्वाहा। ओम ह्रीं बिरजा विशेषण श्री मनुष्यनाथ जनेन्द्राय जलन नमः। शुभांति स्वाहा। ओम ह्रीं शुचि विशेषण श्री मनुष्यनाथ जनेन्द्राय जलन नमः। शुभांति स्वाहा। ओम ह्रीं तीर्थकृत विशेषण श्री मनुष्यनाथ जनेन्द्राय जलन शुभांति नमः। स्वाहा। ओम ह्रीं केवली विशेषण श्री मनुष्यनाथ जनेन्द्राय जलन नमः। शुभांति स्वाहा। ओम ह्रीं ईशान विशेषण श्री मनुष्यनाथ जनेन्द्राय जलन नमः। शुभांति स्वाहा। ओम ह्रीं पूजार विशेषण श्री मनुष्यनाथ जनेन्द्राय जलन नमः। शुभांति स्वाहा। ओम ह्रीं स्नातक विशेषण श्री मनुष्यनाथ जनेन्द्राय जलन नमः। शुभांति स्वाहा। ओम ह्रीं अमल विशेषण श्री मनुष्यनाथ जनेन्द्राय जलन नमः। शुभांति स्वाहा। ओम ह्रीं अनंत दीप्ति विशेषण श्री मनुष्यनाथ जलन जनेन्द्राय नमः। शुभांति स्वाहा। ओम ह्रीं ज्ञानात्मा विशेषण श्री मनुष्यनाथ जनेन्द्राय जलन शुभांति नमः। स्वाहा। ओम ह्रीं स्वयंबुद्ध विशेषण श्री मनुष्यनाथ जनेन्द्राय जलन शुभांति नमः। स्वाहा। ओम ह्रीं प्रजापति विशेषण श्री मनुष्यनाथ जनेन्द्राय जलन नमः। शुभांति स्वाहा। ओम ह्रीं मुक्त विशेषण श्री मनुष्यनाथ जनेन्द्राय जलन नमः। शुभांति स्वाहा। ओम ह्रीं सक्त विशेषण श्री मनुष्यनाथ जनेन्द्राय जलन नमः। शुभांति स्वाहा। ओम ह्रीं निराबाद विशेषण श्री मनुष्यनाथ जनेन्द्राय जलन नमः। शुभांति स्वाहा। ओम ह्रीं निष्फल विशेषण श्री मनुष्यनाथ जनेन्द्राय जलन नमः। शुभांति स्वाहा। ओम ह्रीं भुवनेश्वर विशेषण श्री मनुष्यनाथ जनेन्द्राय जलन शुभांति नमः। स्वाहा। ओम ह्रीं निरंजन विशेषण श्री मनुष्यनाथ जनेन्द्राय जलन नमः। शुभांति स्वाहा। ओम ह्रीं जगत ज्योति विशेषण श्री मनुष्यनाथ जलन जनेन्द्राय नमः। शुभांति स्वाहा। ओम ह्रीं निरोक्ति विशेषण श्री मनुष्यनाथ जनेन्द्राय जलन शुभांति नमः। स्वाहा। ओम ह्रीं अनामय विशेषण श्री मनुष्यनाथ जनेन्द्राय जलन शुभांति नमः। स्वाहा। ओम ह्रीं अचल स्थित विशेषण श्री मनुष्यनाथ जनेन्द्राय जलन शुभांति नमः। स्वाहा। ओम ह्रीं अक्षोभ्य विशेषण श्री मनुष्यनाथ जनेन्द्राय जलन शुभांति नमः। स्वाहा। ओम ह्रीं कूटस्थ विशेषण श्री मनुष्यनाथ जनेन्द्राय जलन शुभांति नमः। स्वाहा। ओम ह्रीं मरुस्थाणु विशेषण श्री मनुष्यनाथ जनेन्द्राय जलन नमः। शुभांति स्वाहा। ओम ह्रीं अक्षय विशेषण श्री मनुष्यनाथ जनेन्द्राय जलन शुभांति स्वाहा। नमः। ओम ह्रीं अग्रणी विशेषण श्री मनुष्यनाथ जनेन्द्राय जलन शुभांति नमः। स्वाहा। ओम ह्रीं ग्रामणी विशेषण श्री मनुष्यनाथ जनेन्द्राय जलन नमः। शुभांति स्वाहा। ओम ह्रीं नेता विशेषण श्री मनुष्यनाथ जनेन्द्राय नमः। जलन शुभांति ओम ह्रीं स्वाहा। प्रणेता विशेषण श्री मनुष्यनाथ जनेन्द्राय जलन नमः। शुभांति स्वाहा। ओम ह्रीं न्यायशास्त्रकृत विशेषण श्री मनुष्यनाथ जनेन्द्राय जलन शुभांति नमः। स्वाहा। ओम ह्रीं शास्ता विशेषण श्री मनुष्यनाथ जनेन्द्राय जलन नमः। शुभांति स्वाहा। ओम ह्रीं धर्मपति विशेषण श्री मनुष्यनाथ जनेन्द्राय जलन नमः। शुभांति स्वाहा। ओम ह्रीं धार्मिक विशेषण श्री मनुष्यनाथ जनेन्द्राय नमः। जलन शुभांति ओम ह्रीं स्वाहा। धर्मात्मा विशेषण मनुष्यनाथ जनेन्द्राय नमः। जलन शुभांति ओम ह्रीं स्वाहा। धर्मकीर्त विशेषण श्री मनुष्यनाथ जनेन्द्राय जलन नमः। शुभांति स्वाहा। ओम ह्रीं वृषध्वज विशेषण श्री मनुष्यनाथ जनेन्द्राय जलन नमः। शुभांति ओम स्वाहा। ह्रीं विश्वाधीश विशेषण श्री मनुष्यनाथ जनेन्द्राय नमः। जलन शुभांति ओम ह्रीं स्वाहा। वृषकेतु विशेषण श्री मनुष्यनाथ जनेन्द्राय नमः। जलन शुभांति ओम ह्रीं स्वाहा। विषायुध विशेषण श्री मनुष्यनाथ जनेन्द्राय नमः। जलन शुभांति ओम ह्रीं स्वाहा। ग्रस विशेषण श्री मनुष्यनाथ जनेन्द्राय नमः। जलन शुभांति स्वाहा। ओम ह्रीं बृहस्पति विशेषण श्री मनुष्यनाथ जनेन्द्राय जलन नमः। शुभांति स्वाहा। ओम ह्रीं वृषभोद्भंग विशेषण श्री मनुष्यनाथ जनेन्द्राय नमः। जलन शुभांति ओम ह्रीं स्वाहा। भर्ता विशेषण श्री मनुष्यनाथ जनेन्द्राय नमः। जलन शुभांति ओम ह्रीं स्वाहा। स्वांग विशेषण श्री मनुष्यनाथ जनेन्द्राय नमः। जलन शुभांति ओम ह्रीं स्वाहा। वृषोद्भव विशेषण श्री मनुष्यनाथ जनेन्द्राय जलन नमः। शुभांति स्वाहा। ओम ह्रीं हिरण्यनामी विशेषण श्री मनुष्यनाथ जनेन्द्राय जलन शुभांति नमः। स्वाहा। ओम ह्रीं भूतात्मा विशेषण श्री मनुष्यनाथ जनेन्द्राय जलन नमः। शुभांति स्वाहा। ओम ह्रीं भूतभृत विशेषण श्री मनुष्यनाथ जनेन्द्राय जलन नमः। शुभांति स्वाहा। ओम ह्रीं भूतभावन विशेषण श्री मनुष्यनाथ जनेन्द्राय जलन शुभांति नमः। स्वाहा। ओम ह्रीं प्रभव विशेषण श्री मनुष्यनाथ जनेन्द्राय जलन नमः। शुभांति स्वाहा। ओम ह्रीं विभव विशेषण श्री मनुष्यनाथ जनेन्द्राय जलन नमः। शुभांति स्वाहा। ओम ह्रीं भास्वान विशेषण श्री मनुष्यनाथ जलन जनेन्द्राय नमः। शुभांति स्वाहा। ओम ह्रीं भव विशेषण श्री मनुष्यनाथ जनेन्द्राय जलन शुभांति नमः। स्वाहा। ओम ह्रीं भाव विशेषण श्री मनुष्यनाथ जनेन्द्राय जलन नमः। शुभांति ओम ह्रीं स्वाहा। भवांतक विशेषण श्री मनुष्यनाथ जनेन्द्राय जलन नमः। शुभांति ओम ह्रीं स्वाहा। हिरण्य गर्भ विशेषण श्री मनुष्यनाथ जनेन्द्राय जलन नमः। शुभांति स्वाहा। ओम ह्रीं श्री गर्भ विशेषण श्री मनुष्यनाथ जनेन्द्राय जलन नमः। शुभांति स्वाहा। ओम ह्रीं प्रभुत विभव विशेषण श्री मनुष्यनाथ जनेन्द्राय जलन नमः। शुभांति स्वाहा। ओम ह्रीं अभव विशेषण श्री मनुष्यनाथ जनेन्द्राय जलन नमः। शुभांति ओम ह्रीं स्वाहा। स्वयं प्रभु विशेषण श्री मनुष्यनाथ जनेन्द्राय नमः। जलन शुभांति ओम ह्रीं स्वाहा। प्रभु आत्मा विशेषण श्री मनुष्यनाथ जनेन्द्राय नमः। जलन शुभांति ओम ह्रीं स्वाहा। भूतनाथ विशेषण श्री मनुष्यनाथ जनेन्द्राय जलन नमः। शुभांति स्वाहा। ओम ह्रीं जगत प्रभु विशेषण श्री मनुष्यनाथ जनेन्द्राय जलन शुभांति नमः। स्वाहा। ओम ह्रीं सर्वाधि विशेषण श्री मनुष्यनाथ जनेन्द्राय नमः। जलन शुभांति ओम ह्रीं स्वाहा। सर्वोदक विशेषण श्री मनुष्यनाथ जनेन्द्राय नमः। जलन शुभांति ओम ह्रीं स्वाहा। सार विशेषण श्री मनुष्यनाथ जनेन्द्राय नमः। जलन शुभांति ओम ह्रीं स्वाहा। सर्वज्ञ विशेषण श्री मनुष्यनाथ जनेन्द्राय जलन नमः। शुभांति ओम ह्रीं स्वाहा। सर्वदर्शन विशेषण श्री मनुष्यनाथ जनेन्द्राय जलन नमः। शुभांति ओम स्वाहा। ह्रीं सर्वात्मा विशेषण श्री मनुष्यनाथ जनेन्द्राय जलन नमः। शुभांति ओम स्वाहा। ह्रीं सर्वलोकेश विशेषण श्री मनुष्यनाथ जनेन्द्राय जलन नमः। शुभांति स्वाहा। ओम ह्रीं सर्वविद विशेषण श्री मनुष्यनाथ जनेन्द्राय जलन शुभांति नमः। स्वाहा। ओम ह्रीं सर्वलोकजित विशेषण श्री मनुष्यनाथ जनेन्द्राय जलन नमः। शुभांति स्वाहा। ओम ह्रीं सुगति विशेषण श्री मनुष्यनाथ जनेन्द्राय जलन नमः। शुभांति ओम स्वाहा। ह्रीं सुश्रुत विशेषण श्री मनुष्यनाथ जनेन्द्राय नमः। जलन शुभांति ओम ह्रीं स्वाहा। सुभाग विशेषण श्री मनुष्यनाथ जनेन्द्राय नमः। जलन ओम शुभांति ह्रीं स्वाहा। सूरी विशेषण श्री मनुष्यनाथ जनेन्द्राय नमः। जलन शुभांति ओम ह्रीं स्वाहा। सुश्रुत विशेषण श्री मनुष्यनाथ जनेन्द्राय नमः। जलन शुभांति ओम ह्रीं स्वाहा। सुश्रुत विशेषण श्री मनुष्यनाथ जनेन्द्राय नमः। जलन शुभांति ओम स्वाहा। ह्रीं विश्वत्वाद विशेषण श्री मनुष्यनाथ जनेन्द्राय जलन नमः। शुभांति ओम स्वाहा। ह्रीं विश्व शीर्ष विशेषण श्री मनुष्यनाथ जनेन्द्राय जलन नमः। शुभांति स्वाहा। स्वाहा। ओम शुचि श्रावा विशेषण श्री जनेन्द्राय जलन नमः। समाप्ति स्वाहा। ओम सहस्र शीर्ष विशेषण श्री जनेन्द्राय जलन नमः। समाप्ति स्वाहा। ओम क्षेत्रज्ञ विशेषण श्री जनेन्द्राय नमः। जलन समाप्ति ओम स्वाहा। सहस्राक्ष विशेषण श्री जनेन्द्राय नमः। जलन समाप्ति ओम स्वाहा। सहस्रपाद विशेषण श्री जनेन्द्राय जलन नमः। समाप्ति स्वाहा। ओम भूत भव्य भवगतर्ता विशेषण श्री जनेन्द्राय जलन नमः। समाप्ति स्वाहा। ओम विश्व विद्या महेश्वर विशेषण श्री जनेन्द्राय जलन नमः। समाप्ति स्वाहा। ओम स्तविष्ट विशेषण श्री जनेन्द्राय नमः। जलन समाप्ति ओम स्वाहा। स्तविर विशेषण श्री जनेन्द्राय नमः। जलन समाप्ति ओम स्वाहा। ज्येष्ठ विशेषण श्री जनेन्द्राय नमः। जलन समाप्ति ओम स्वाहा। पृष्ठ विशेषण श्री जनेन्द्राय नमः। जलन समाप्ति ओम स्वाहा। प्रेष्ठ विशेषण श्री जनेन्द्राय नमः। जलन समाप्ति ओम स्वाहा। वृद्धि विशेषण श्री जनेन्द्राय नमः। जलन समाप्ति ओम स्वाहा। श्रेष्ठ विशेषण श्री जनेन्द्राय नमः। जलन समाप्ति ओम स्वाहा। गरिष्ठ विशेषण श्री जनेन्द्राय जलन नमः। समाप्ति स्वाहा। ओम बहिष्ठ विशेषण श्री जनेन्द्राय नमः। जलन समाप्ति ओम स्वाहा। श्रेष्ठ विशेषण श्री जनेन्द्राय नमः। जलन समाप्ति ओम स्वाहा। अरिष्ट विशेषण श्री जनेन्द्राय नमः। जलन समाप्ति ओम स्वाहा। वसुधि विशेषण श्री जनेन्द्राय नमः। जलन समाप्ति ओम स्वाहा। विश्वभुट विशेषण श्री जनेन्द्राय नमः। जलन समाप्ति ओम स्वाहा। श्रेष्ठ विशेषण श्री जनेन्द्राय जलन नमः। समाप्ति ओम स्वाहा। विश्ववेद विशेषण श्री जनेन्द्राय नमः। जलन समाप्ति ओम स्वाहा। विश्वभुक विशेषण श्री जनेन्द्राय नमः। जलन समाप्ति ओम स्वाहा। विश्व नायक विशेषण श्री जनेन्द्राय जलन नमः। समाप्ति स्वाहा। बदल लीजिएगा आप। श्री जनेन्द्राय नमः। जलन समाप्ति ओम स्वाहा। विश्वरूपात्मा विशेषण श्री जनेन्द्राय नमः। जलन समाप्ति ओम स्वाहा। विश्वजित विशेषण श्री जनेन्द्राय नमः। जलन समाप्ति स्वाहा। ओम विशेषण श्री जनेन्द्राय नमः। जलन समाप्ति ओम स्वाहा। विभव विशेषण श्री जनेन्द्राय नमः। जलन समाप्ति स्वाहा। ओम विभय विशेषण श्री जनेन्द्राय जलन नमः। समाप्ति स्वाहा। ओम वीर विशेषण श्री जनेन्द्राय नमः। जलन समाप्ति ओम स्वाहा। शोक विशेषण श्री जनेन्द्राय जलन नमः। समाप्ति ओम स्वाहा। विजर विशेषण श्री जनेन्द्राय नमः। जलन समाप्ति ओम स्वाहा। जरन विशेषण श्री जनेन्द्राय नमः। जलन समाप्ति ओम स्वाहा। पराग विशेषण श्री जनेन्द्राय नमः। जलन समाप्ति ओम स्वाहा। विरत विशेषण श्री जनेन्द्राय नमः। जलन समाप्ति ओम स्वाहा। असंग विशेषण श्री जनेन्द्राय नमः। जलन समाप्ति ओम स्वाहा। विमुक्त विशेषण श्री जनेन्द्राय जलन नमः। समाप्ति स्वाहा। ओम बीत विशेषण श्री जनेन्द्राय जलन नमः। समाप्ति स्वाहा। ओम विनय जनता बंधु विशेषण श्री जनेन्द्राय जलन नमः। समाप्ति स्वाहा। ओम विलयनाशेष कलमस विशेषण श्री जनेन्द्राय जलन नमः। समाप्ति स्वाहा। ओम वियोग विशेषण श्री जनेन्द्राय जलन नमः। समाप्ति स्वाहा। ओम योगविद विशेषण श्री जनेन्द्राय जलन नमः। समाप्ति स्वाहा। ओम विद्वान विशेषण श्री जनेन्द्राय जलन नमः। समाप्ति स्वाहा। ओम विधाता विशेषण श्री जनेन्द्राय जलन नमः। समाप्ति स्वाहा। ओम सुविधि विशेषण श्री जनेन्द्राय नमः। जलन समाप्ति स्वाहा। ओम सुधि विशेषण श्री जनेन्द्राय जलन नमः। समाप्ति स्वाहा। ओम ह्रीं शांति भाग विशेषण श्री जनेन्द्राय जलन नमः। समाप्ति स्वाहा। ओम पृथ्वी मूर्ति विशेषण श्री जनेन्द्राय जलन नमः। समाप्ति स्वाहा। ओम शांति भाग विशेषण श्री जनेन्द्राय जलन नमः। समाप्ति स्वाहा। ओम ह्रीं सलिलात्मा विशेषण श्री जनेन्द्राय जलन नमः। समाप्ति स्वाहा। ओम ह्रीं वायु मूर्ति विशेषण श्री जनेन्द्राय जलन नमः। समाप्ति स्वाहा। ओम ह्रीं असंगात्मा विशेषण श्री जनेन्द्राय जलन नमः। समाप्ति स्वाहा। ओम ह्रीं बहिन मूर्ति विशेषण श्री जनेन्द्राय जलन नमः। समाप्ति स्वाहा। ओम ह्रीं अधर्मक विशेषण श्री जनेन्द्राय जलन नमः। समाप्ति स्वाहा। ओम ह्रीं परम सुयज्वा विशेषण श्री जनेन्द्राय जलन नमः। समाप्ति स्वाहा। ओम ह्रीं अजात्मा विशेषण श्री जनेन्द्राय जलन नमः। समाप्ति स्वाहा। ओम ह्रीं सुत्वा विशेषण श्री जनेन्द्राय जलन नमः। समाप्ति स्वाहा। ओम ह्रीं सुत्राम पूजित विशेषण श्री जनेन्द्राय जलन नमः। समाप्ति स्वाहा। ओम ह्रीं ऋत्विक विशेषण श्री जनेन्द्राय जलन नमः। समाप्ति स्वाहा। ओम ह्रीं अमरहम यज्ञपति विशेषण श्री जनेन्द्राय जलन नमः। समाप्ति स्वाहा। ओम ह्रीं याज विशेषण श्री जनेन्द्राय नमः। जलन समाप्ति ओम ह्रीं स्वाहा। अंग विशेषण श्री जनेन्द्राय नमः। जलन समाप्ति ओम ह्रीं स्वाहा। अमृत विशेषण श्री जनेन्द्राय जलन नमः। समाप्ति ओम ह्रीं स्वाहा। अभि विशेषण श्री जनेन्द्राय नमः। जलन समाप्ति ओम ह्रीं स्वाहा। गौ मूर्ति विशेषण श्री जनेन्द्राय जलन नमः। समाप्ति स्वाहा। ओम ह्रीं अमूर्तात्मा विशेषण श्री जनेन्द्राय जलन नमः। समाप्ति स्वाहा। ओम ह्रीं निर्लेप विशेषण श्री जनेन्द्राय जलन नमः। समाप्ति स्वाहा। ओम ह्रीं निर्मल विशेषण श्री जनेन्द्राय जलन नमः। समाप्ति स्वाहा। ओम ह्रीं अचल विशेषण श्री जनेन्द्राय नमः। जलन समाप्ति स्वाहा। ओम ह्रीं सौम मूर्ति विशेषण श्री जनेन्द्राय जलन नमः। समाप्ति स्वाहा। ओम ह्रीं सुस्वात्मा विशेषण श्री जनेन्द्राय जलन नमः। समाप्ति स्वाहा। ओम ह्रीं सूर्य मूर्ति विशेषण श्री जनेन्द्राय जलन नमः। समाप्ति स्वाहा। ओम ह्रीं महाप्रभ विशेषण श्री जनेन्द्राय जलन नमः। समाप्ति स्वाहा। ओम ह्रीं मंत्रविद विशेषण श्री जनेन्द्राय जलन नमः। समाप्ति स्वाहा। ओम ह्रीं मंत्रकृत विशेषण श्री जनेन्द्राय जलन नमः। समाप्ति स्वाहा। ओम ह्रीं अंतर्लग विशेषण श्री जनेन्द्राय जलन नमः। समाप्ति स्वाहा। ओम ह्रीं स्वतंत्र विशेषण श्री जनेन्द्राय नमः। जलन समाप्ति ओम स्वाहा। ह्रीं तंत्रकृत विशेषण श्री जनेन्द्राय जलन नमः। समाप्ति स्वाहा। ओम ह्रीं स्वतंत्र विशेषण श्री जनेन्द्राय नमः। जलन समाप्ति स्वाहा। ओम ह्रीं कृतांत तांत विशेषण श्री जनेन्द्राय नमः। जलन समाप्ति ओम ह्रीं स्वाहा। कृतांत कृत विशेषण श्री जनेन्द्राय जलन नमः। समाप्ति स्वाहा। ओम ह्रीं कृति विशेषण श्री जनेन्द्राय नमः। जलन समाप्ति ओम ह्रीं स्वाहा। कृतार्थ विशेषण श्री जनेन्द्राय नमः। जलन समाप्ति ओम ह्रीं स्वाहा। सत्कृत विशेषण श्री जनेन्द्राय नमः। जलन समाप्ति ओम ह्रीं स्वाहा। कृत क्रेतु विशेषण श्री जनेन्द्राय जलन नमः। समाप्ति स्वाहा। ओम ह्रीं कृत कृत विशेषण श्री जनेन्द्राय जलन नमः। समाप्ति स्वाहा। ओम ह्रीं मृत्युंजय विशेषण श्री जनेन्द्राय जलन नमः। समाप्ति स्वाहा। ओम ह्रीं अमृत्यु विशेषण श्री जनेन्द्राय जलन नमः। समाप्ति स्वाहा। ओम ह्रीं आत्मा अमरात्मात्मा विशेषण श्री जनेन्द्राय जलन नमः। समाप्ति स्वाहा। ओम ह्रीं नित्य विशेषण श्री जनेन्द्राय जलन नमः। समाप्ति स्वाहा। ओम ह्रीं अमरोद्भव विशेषण श्री जनेन्द्राय जलन नमः। समाप्ति स्वाहा। ओम ह्रीं ब्रह्मनिष्ठ विशेषण श्री जनेन्द्राय जलन नमः। समाप्ति स्वाहा। ओम ह्रीं ब्रह्मरूप विशेषण श्री जनेन्द्राय जलन समाप्ति नमः। स्वाहा। ओम ह्रीं परम ब्रह्म विशेषण श्री जनेन्द्राय जलन समाप्ति नमः। स्वाहा। ओम ह्रीं ब्रह्मात्मा विशेषण श्री जनेन्द्राय जलन समाप्ति नमः। स्वाहा। ओम ब्रह्म संभव विशेषण श्री जनेन्द्राय जलन नमः। समाप्ति स्वाहा। ओम ह्रीं महाब्रह्मपति विशेषण श्री जनेन्द्राय जलन नमः। समाप्ति स्वाहा। ओम ह्रीं ब्रह्मोट विशेषण श्री जनेन्द्राय जलन नमः। समाप्ति स्वाहा। ओम ह्रीं महाब्रह्म पद्मेश्वर। विशेषण श्रुता जनेन्द्राय नमः। ओम सुप्रसन्न विशेषण श्रुता जनेन्द्राय नमः। ओम प्रसन्न आत्मा विशेषण श्रुता जनेन्द्राय नमः। ओम धर्म दम प्रभु विशेषण श्रुता जनेन्द्राय नमः। ओम प्रशांत आत्मा विशेषण श्रुता जनेन्द्राय नमः। ओम प्रशांत आत्मा विशेषण श्रुता जनेन्द्राय नमः। ओम प्रशम आत्मा विशेषण श्रुता जनेन्द्राय नमः। ओम पुराण पुरुष विशेषण श्रुता जनेन्द्राय नमः। ओम पुराण पुरुषोत्तम विशेषण श्रुता जनेन्द्राय नमः। महाशोक ध्वज विशेषण श्रुता जनेन्द्राय नमः। ओम अशोक विशेषण श्रुता जनेन्द्राय नमः। ओम विशेषण श्रुता जनेन्द्राय नमः। ओम सृष्टा विशेषण श्रुता जनेन्द्राय नमः। ओम पद्म विष्टर विशेषण श्रुता जनेन्द्राय नमः। ओम प्रवेश विशेषण श्रुता जनेन्द्राय नमः। ओम संभूति विशेषण श्रुता जनेन्द्राय नमः। ओम नामी विशेषण श्रुता जनेन्द्राय नमः। ओम अनुत्तर विशेषण श्रुता जनेन्द्राय नमः। ओम पद्मयोनि विशेषण श्रुता जनेन्द्राय नमः। ओम जगदयोनि विशेषण श्रुता जनेन्द्राय नमः। ओम विशेषण श्रुता जनेन्द्राय नमः। ओम विशेषण श्रुता जनेन्द्राय नमः। ओम ईश्वर विशेषण श्रुता जनेन्द्राय नमः। ओम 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 विशेषण श्रुता जनेन्द्राय नमः। ज्येष्ठ विशेषण श्रुता जनेन्द्राय नमः। विशेषण श्रुता जनेन्द्राय नमः। विशेषण श्रुता जनेन्द्राय नमः। गुणी विशेषण श्रुता जनेन्द्राय नमः। गुणाकर विशेषण श्रुता जनेन्द्राय नमः। बुद्धि विशेषण श्रुता जनेन्द्राय नमः। गुणांक विशेषण श्रुता जनेन्द्राय नमः। स्वाहा। आज के मां मोक्ष कल्याण की। देखिए, आप सबका जीवन मंगलकारी बने, यही प्रभु से प्रार्थना करेंगे और भावना करेंगे। ये शांति धारा जो कर रहा है, अपन भावों से संवेद शिखर चल के करते हैं भावपूर्वक। और जो बाद में आए हैं, अभी भी यदि उनका मन शांति धारा करने का हो रहा है तो आ जाए मेरे पास। आप भी श्रावक श्रेष्ठी बने कि मैंने भी दान के माध्यम से शांति धारा की थी। ऐसे महामहोत्सव के दिवस पर अभी भी किन्हीं का मन बन रहा हो जो बाद में आए, जिन्हें जानकारी नहीं है, सिर्फ 11,000 की राशि अभी नहीं लाए, नहीं दीजिएगा, साल भर बाद में भेज दीजिएगा, किंतु पुण्य अवसर करके ले जाओ। और एक चांदी का कलश आपको भेंट में मिलेगा जो आप अपने घर लेकर के जाएंगे। 11,000 वालों को भी चांदी का एक छोटा कलश मिलेगा घर ले जाने के लिए। हाँ, अभी पैसे जो लगे जमा करना, नहीं करना तब करना, किंतु पुण्य बढ़ा लेना, इसलिए मैं बार बार कहता हूं। अथ शांति धारा प्रारंभते। ओम ह्रीं श्रीं क्लीं ऐं अर्हं वं मं हम सम तम पम बम बम मम मम हम हम सम सम तम तम पम पम झम झम झिम झिम छीम छीम द्राम द्राम द्रीम द्रीम द्रावै द्रावै नमोरते भगवते श्रीमते। ओम ह्रीं क्रों मम पापम खंडे खंडे जय जय दय दय पच पच पाचे पाचे। ओम नमो अर्हं झम झीम छीम हम शा जम भम रा या शा छाम छीम छूम छे छई छोम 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 छम छा छीम राम ह्रीं ह्रोम ह्रे ह्रौ ह्रोम ह्रम ह्रा द्राम द्रीम द्रावै द्रावै नमोरते भगवते श्रीमते। ठाडस्माकं परम पूज्य आचार्य भगवंत गुरुवर श्री विद्यासागर जी महामुनिंद्र आरोग्यार्थम निरापक समण श्री समय सागर जी श्री योग सागर जी श्री नियम सागर जी ज्ञानोदयति क्षेत्र निरापक समण श्री सुधा सागर जी महामुनिंद्राय समस्त भारतवर्ष में जितने आचार्य मुनियार का संग आरोग्यार्थम श्रीरस्तु वृद्धिरस्तु तुष्टिरस्तु पुष्टिरस्तु शांतिरस्तु कांतिरस्तु कल्याणमस्तु स्वाहा। एवं अस्माकं कार्य सिद्धार्थम सर्वविघ्नवार्थम श्रीमद् भगवत अर्ह सर्वक परमेष्टि परम पवित्राय नमो नमः। श्रावक श्रेष्ठ श्रीमान मंगतू राम जी श्रीमती बिमला देवी जी पारस जी अलका जी ताराचंद जी तरुण जी प्रियंका जी सुरेश जी उर्मिला जी अभिषेक आंचल अद्वित नरेश बीना अंशुल श्रेया राजेंद्र राहुल सुरवीन रौनक वंदना अशोक मनीषा पुलकित मोहित तनिष एसनी पर्णवी सीता समस्त परिवार जयंती परिवार अलवर निवासना पूरे परिवार के लिए बहुत बहुत मंगल भावना और शुभकामना। श्रेष्ठ श्रीमान कबरलाल जी महावीर प्रसाद जी अशोक जी श्रीमती सुशीला जी सुरेश जी श्रीमती शांता जी बिमला जी श्रीमती तारिका जी बिमल जी जैन श्रीमती तारिका जी जैन विनीत जी श्रीमती सुचि जी विकास जी श्रीमती श्रद्धा जी बिना जी श्रीमती ईशा जी विवेक जी अर्षभ जी आदि जी विवान जी अरहन जी बान्या पाटनी परिवार निवान समस्त पाटनी परिवार are के मालवर परिवार किशनगढ़ निवासना समस्त परिवार है। श्रेष्ठ श्रीमान जिनेन्द्र प्रकाश जी श्रीमती मालती जी जैन सिद्धार्थ जैन पारुल जैन पारस जैन मनीषा जैन रोजी जैन सोनिया जैन आशी जैन सिद्धार्थ पारुल के लिए विशेष विशेष मंगल भावना के साथ विशेष मंगल भावना देहरादून परिवार से। श्रेष्ठ श्रीमान राजेंद्र कुमार जैन श्रीमती कामनी जैन सौरभ जैन श्रीमती रुचि जैन संसिता जैन वर्षिका जैन स्वाति जैन सुश्रुत जैन वर्षा जैन प्रतीक जैन सुब्रत जैन सुकृत जैन याना जैन राहुल जैन शिल्पी जैन राजकुमारी जैन समस्त परिवार वर्षा मेडिकल सागर निवासना श्रेष्ठ श्रीमान यश विजय जी जैन आरोग्यार्थम समस्त बाधी निवारणार्थम उषा जैन गौरव जैन मेघा जैन कविता जैन सौरभ जैन चारवी जैन दिल्ली निवासना श्रेष्ठ श्रीमान विनोद कुमार जैन श्रीमती सुलेखा जैन अभिषेक जैन श्रीमान रोहित जैन श्रीमती सोनम जैन महुरानीपुर झांसी वाले पूरे पूरे परिवार को बहुत बहुत शुभकामना और मंगल भावना प्रेषित करता हूँ। ज्ञानोदय में प्रतिदिन महाशांति धारा करने वाले परिवार श्रेष्ठ श्रीमान सुभाष जी श्रीमती सरोज जी रेणु जी अंजलि जी आरती जी आरव कुमम कमल सदेव सानवी आदित्य प्रधान परिवार सोनीपत में समस्त परिवार श्री शांति भट्टारक पादपत प्रसाद सद्धर्म श्रीवल आयु आरोग्य ऐश्वर्य अभिवृद्धिरस्तु सद्धर्म स्वशिष्य परिवर्ग प्रसन्तुनः। ओम वृषवाद श्री वर्धमान पर्यंता चतुर्विंशति अरंतो भगवंता सर्वज्ञ परमंगलाब्धया समस्त शांतिहारता पद्धतो श्रेता षट्चतुर्गुण शक्ता परमेश्वरी परमपताय सम्यक ज्ञान स्वयं सिद्धाय बुद्धाय परमात्मने परम सुखाय त्रिलोक मही व्याप्त अनंत संसार चकुणदानंत ज्ञान दर्शन भी सुखदाय त्रिलोक शंकराय सत्य ज्ञान सद ब्रह्म भरत फला मंडल मंडिताय ऋषि हरका श्रावक श्राविका प्रमुख चतुर संघोप सर्ग विनाशनाय घाती कर्म शंकराय अजरा अस्माकम श्रेष्ठ स्वराज जी जैन श्रीमती सुशीला जी जैन समस्त परिवार समर्थ के जन्मदिन के अवसर पर समस्त परिवार से दिनेश जैन अलका जैन अरहम जैन दिल्ली निवास समस्त परिवार, सुभाष चंद जी मनोज जी अमित जी दीपक जी कांदा जिला शामली निवासना पदम जैन जी श्रीमती कांता जी जैन भोपाल निवासना नंदकिशोर जी मीना देवी जी राजेश जी मनीष जी मुंबई काठमांडू नेपाल निवासना आनंद कुमार मीना जैन सिंघई सुमन जी जैन समस्त परिवार से मुंगावली निवासना देवेंद्र शाह सपरिवार अमेरिका निवासना संस्कृति श्रीश नेपाकर अर्चना श्रीश विजय कुमार जी निभाकर नासिक निवासना विनय कुमार जी मुक्ता जी निखिल जी श्वेता जी सपरिवार समस्त परिवार के स्वास्थ्य लाभ की विशेष भावना करता हूँ। छाया जी क्षमा जी जैन गजराजमल जी जैन सोनिका जी नंदिनी जी अभिनी जी नितेश जी नीलम जी यशिका जी जैन समस्त परिवार भोपाल निवासना विमल चंद जी बंदा जी नितेश जी न्याति जी निमति जी नवनीत जी शिल्पा जी नमन जी नयन जी जैन इंदौर निवासना पुणे निवासना महावीर प्रसाद जी जी श्रीमती देवी जी जैन मनोज जैन गुणमाला जैन महेश जैन अलका जैन मनीष जैन जी ठोलिया ज्योति जैन श्रेया जैन जनीसा जैन समस्त परिवार बेंगलोर निवासना समस्त परिवार की बहुत बहुत शुभकामना। सुभाष जी जयश्री जी प्रीतेश जी सपना जी प्रियांश जी रीनल जी आरबी जी केयान जी गांधी परिवार सूरत निवासना ऋचा जी संकल्प जी बड़ौत निवास समस्त परिवार देवेंद्र कुमार जी ब्रजमाला जी आरोग्यार्थम समस्त परिवार से उषा जैन धरणेंद्र जैन पूजा जैन बालाघाट निवास समस्त परिवार रिहान जैन प्रथम देव दर्शन उपलक्ष्य में उमरावमल जी प्रवीण जी जैन परग जी जैन यूएसए निवासना समस्त परिवार से सुरेखा जैन रविंद्र दोषी जी रविंद्र मानकचंद जी दोषी कोरोना रोग निवारण बारामती निवासना प्रमिला जी हुकमचंद जी आदिश जी अमित जी चंदा जी प्रमिला जी मनीष जी अलका जी जिनम जी गारोट वाले नूतन घर प्रवेश उपलक्ष्य इंदौर निवास समस्त परिवार डॉक्टर SK Pataudi doctor Beena ji Pataudi Smriti Samarth baby Ayesha Shraddha Rohit doctor Shanti ji Shobha ji Devkumar ji Sulochana ji समस्त परिवार जहां जहां भी निवास करते समस्त परिवार को लिए बहुत बहुत शुभकामना। अजमेर निवासना सुभाष जी उषा जी ईशान जी कृति जी जन्मदिन की शुभकामना। मध्य प्रदेश में न्यायिक सेवा हेतु विशेष भावना करता हूं कि कृति के लिए और ईशान के लिए बांदा निवासना पूरे परिवार के लिए निष्ठा जैन को जन्मदिन की बहुत विवाह वर्षगांठ की बहुत बहुत सारी शुभकामना। निष्ठा बहन समस्त परिवार से जय कुमार जैन अर्पित जैन मुकुल जैन प्रतिभा जैन बेंगलोर देहरादून निवासना समस्त परिवार से ऋषभ पलाश ऋषभ जैन जिनेन्द्र बहुत शुभकामना स्वास्थ्य लाभ के सुरेंद्र कुमार जी जैन के लिए अशोक कुमार जी जैन एडवोकेट उषा जी प्रमोद जी शशि जी संजय जी स्वीटी जी अक्षय जी अभिनी जी अजमेर निवासना श्रीमती रमा जी अनंत जी सुरेंद्र जी सचिन जी पल्लवी जी ईशा जी अर्चित जी आगरा निवासना विकास जी अनिल जी जयकुमार जी झांझरी परिवार विनय जी जैन जयपुर निवासना सुधीर सुनीता दिव्यांश वंदना नीलेश मीतू समस्त परिवार जयपुर निवासना दीप्ति जैन सुजय जैन दिव्या जैन दिग्विजय जयकुमार शाह ईशान जैन समस्त परिवार निगड़ी वाले पुणे निवासना समस्त परिवार पूरे परिवार शुभकामना। सतीश चंद जी निर्मल जी पूनम जी बीरन जी टोनी शालिनी पंकज अर्चना भरत कपिल ऋषभ श्रुति खुशी चिन्नी आर्या शिवी भक्ति समस्त परिवार अजमेर निवासना संपत राज जी सुशील जी श्रीमती सुशीला ना सुशीला जी जैन चेतन जी सुनीता जी ब्रह्मचारिणी करुणा दीदी मोक्ष भावी आशीष कुमार जी जैन स्नेहलता जी जैन समस्त परिवार गदिया परिवार अजमेर निवासना श्रीमती नूतन देवी जी मनीष जी सरोज जी अमित जी सुमन जी आयुष जी शुभम जी गोल्डी जी अरहन जी यश जी टीकमगढ़ टीकम चंद जी जैन समस्त परिवार गदिया परिवार श्रेष्ठ श्रीमान क्या नाम लिखा लीश जी प्रमोद देवी श्रेष्ठी दुली चंद जी जैन श्रीमती प्रमोद देवी जी जैन पुष्पन जी विवेक जी समस्त परिवार से कोहले परिवार अजमेर निवासना अजमेर पेंट्स परिवार दिनेश कुमार जी जैन अंकुर कुमार जी जैन अंकित जी जैन देवड़ी साहेगढ़ वाले अर्चिता जैन आरोग्यार्थम समस्त परिवार से अमित कुमार जी जैन डीके जैन अतुल जैन अभिषेक जैन सिरोही ठीक वाला अशोकनगर निवासना समस्त अशोकनगर पूरे परिवार शुभकामना। श्रीमती प्रकाश देवी जी जैन अजय जी जैन प्रभा जी जैन विजय जैन शशांक उषा सुशीला समृद्धि कनिका कनिष्का गोधा परिवार किशनगढ़ मकराना निवासना, दिवाकर जैन, श्रीमती सीमा जैन, दीक्षा जैन, ऋषभ जैन अजमेर निवासना, पूरे परिवार के लिए बहुत बहुत शुभकामना। श्रेष्ठ श्रीमान अतुल जैन, श्रीमती मधु जी पाटनी, समस्त परिवार के लिए बहुत बहुत शुभकामना मंगल भावना। विपिन जैन, श्रीमती रिंके जैन, ईशु ताशु, रितिका गीतिका जैन, समस्त परिवार अजमेर निवासना। श्रेष्ठ श्रीमान दिलीप जैन, श्रीमती भारती राखी जैन, लकी जैन, मीनल जैन, ईशा जैन, लाभांश जैन, सोगानी परिवार अजमेर निवासना, समस्त तीर्थ रक्षक, समस्त गौरक्षक परिवार सबके अभी और जो भी नाम रह गए शेष लूंगा। व्याधिम गणंतो व्याधिम गणंतो व्याधिकराय ओम राम ह्रीम रूम राम रास्य अवसरमा मम सर्वविघ्न शांतिम करो कुरु स तुष्टिम करो कुरु स पुष्टिम करो कुरु स्वाहा। मम कामम प्रति कामम वरी कामम क्रोधम पापम वैरम च अग्निवायुभयम सर्वशत्रु विघ्नम सर्वोपसर्गम सर्वविघ्नम राजमयम सर्वचोरदुष्टमयम सर्वसिक सिंहादिभयम सर्वग्रहभयम सर्वदोष व्याधिम नामरम च सर्व परमंत्रम सर्व आत्मघातम परघातम च सर्व स्थूल रोगम कुक्षिरोगम अक्षिरोगम सर्वरोगम जररोगम हृदय रोगम मधुरोगम समस्त रोगम च संधर्मारे सर्वगजस्सु गो महिष्मारे सर्वास्य मुक्तो गलपत्र पुष्प फलमारे राष्ट्रमारे क्रूर वैताल साकनी डाकनी भयानी सर्वेदनीयम सर्वमोहनीयम सर्वासमारे। अस्माकं श्रावक श्रेष्ठ श्रीमान कमरलाल जी, महावीर प्रसाद जी जैन, अशोक कुमार, श्रीमती सुशीला, सुरेश जी, श्रीमती शांता, बिमल जी, श्रीमती तारिका, विनीत जी, सुचि जी, विकास जी, श्रद्धा जी, विनय जी, ईसा जी, विवेक जी, ऋषभ जी, आदि जी, विवान जी, आराधन अरहन जी, निवान जी, वान्या जी, पाटनी परिवार, समस्त परिवार के लिए बहुत बहुत शुभकामना मंगल भावना। श्रेष्ठ मंगतुराम जी, बिमला देवी जी, पारस जी, अलका जी, ताराचंद जी, तरुण जी, प्रियंका जी, सुरेश चंद जी, उर्मिला जी, अभिषेक जी, आंचल जी, अद्भुत जी, नीरज जी, बीना जी, अंशुल जी, श्रेया जी, राजेंद्र जी, राहुल जी, सुरभि जी, रौनक जी, वंदना जी, अशोक जी, मनीषा जी, पुलकित जी, नोहे जी, तनिष, एसनी, प्रणवी, ईशिता, समस्त जयंती परिवार अलवर निवासना। श्रेष्ठ श्रीमान जिनेन्द्र प्रकाश जी, श्रीमती मालती जी, सिद्धार्थ जैन, पारुल जी, पारुल सिद्धार्थ के लिए विशेष मंगल भावना और विश्वविद्य विशेष कामना। पारा जी, मनीषा जी, रोजी जी, सोनिया जी, आशी जी, समस्त परिवार देहरादून निवासना। श्रेष्ठ श्रीमान विनोद कुमार जैन, श्रीमती सुलेखा जी जैन, अभिषेक जैन, श्रीमान रोहित जैन, श्रीमती सोनम जैन, महारानीपुर झांसी निवासना। यश विजय जी जैन, उषा जी जैन, गौरव मेघा की कविता सौरभ चारवी दिल्ली निवासना। यश विजय के लिए विशेष शुभकामना स्वास्थ्य लाभार्थम। राजेंद्र कुमार जैन, कामनी जैन, सौरभ जैन, रुचि जैन, संसिता जैन, वरुष्का जैन, स्वाति जैन, सुरसुद जैन, वर्षा जैन, प्रतीक जैन, सुब्रत जैन, शुक्र जैन, याना जैन, राहुल जैन, शिल्पी जैन, राजकुमारी जैन, समस्त परिवार वर्षा मेडिकल सागर निवासना। समस्त तीर्थ रक्षक, समस्त गौरक्षक परिवारों में से श्रेष्ठ श्रीमान मधुलिका जी जैन, सोहेल जी जैन, सुनील कुमार जी जैन, श्रेयांश कुमार जी जैन, दिल्ली निवासना। सुधा जैन, सुखमाल जी जैन, दिल्ली निवासना। कृति जैन, पुत्री उषा सुभाष चंद जी जैन, जबलपुर निवासना। डॉक्टर ऐश्वर्या जैन, अनिमेश जैन, सपना जैन, सुरंजन, प्रियांशी जैन, भोपाल निवासना। अनुश्री जैन, पुत्री राजेश जैन, कृतिका जैन, मेरठ निवास। उर्मिला जैन, पत्नी यशोधरा मेहता जी जैन, बांसवाड़ा निवासना। सरला जैन, पवन कुमार जी जैन, केसरगंज में निवासना। श्रीमती ऋचा जैन, पत्नी राम सेवक जी जैन, झांसी निवासना। ओम चंद जी, कोमल चंद जी, माणक चंद जी जैन, अजमेर निवासना। सुभाष चंद जी, मनोज जी, अमित जी, दीपक जी जैन, कांदला जिला शामली वाले निर्माण लाडू। बहुत बहुत शुभकामना पूरे परिवार के लिए, बहुत सारी शुभकामना। अशुभ करंजन दुखानी, अशुभ करंजन दुखानी, अशुभ करंजन दुखानी, दुष्ट कृतान मंत्र तंत्र दृष्टि मिष्टि छल छद्र दुष्ट देव दाना भी ननासन योग निकृत दोषान षष्टकली नागजनित विस्मारी स्थावर जंगम रसिक सर्पाधिकृत दोषान सर सियाच प्रद दोषान टमाटन विद्वेषन मोहन वसीकरण दोषान ओम ह्रीं अस्मद् श्री दिगंबर जैन ज्ञानोदिति छित नारिली अस्य प्रसिद्धार्थम जगत प्रसिद्धार्थम समस्त निर्वाणकार सनंद संपन्नार्थम चक्रम विक्रम सत्व तेजो बल सौर वीर शांति पूरा पूरा सर जीवानंदनम सर जनानंदनम सर भव्यानंदनम सर गोकुलानंदनम सर राजानंदनम सर रामनगर खेट करवट पट्टा पत्तन धार्मिक संभानंदनम सर्वानंदनम क्रो क्रो स्वाहा। यत् सुखम त्रिश्लोकेषु व्याधि वृषम वर्जितम अभ्यम क्षरोग सस्रेस्तु विधेयते श्री शांतिरस्तु शिवमस्तु जयोस्तु नित्यमारोग्यमस्तु। अस्माकं समस्त शांति हरता परिवार उपस्थित सर्व जिनका भी आज जन्म, जिनके भी शादी की साल, जिनके परिवार में मुख्य मांगलिक कार्यक्रम है, जो भी जहां भी जैसा बीमार है, उन सब परिवारों के लिए बहुत सारी शुभकामनाएं के साथ तुष्टिरस्तु पुष्टिरस्तु समृद्धिरस्तु कल्याणमस्तु सुखमस्तु अभिवृद्धिरस्तु दीर्घायुरस्तु कुल गोत्र धन्नानि सदा सन्तु सद्धर्म श्रीवलायु आरोग्य ऐश्वर्य अभिवृद्धिरस्तु। ओम ह्रीं श्रीं क्लीं ऐं मरमस्य अवसनाद् विद्यायण वरिन्ताणं रोम सर्व शांतिं कुरु कुरु स्वाहा। ओम ह्रीं श्रीं क्लीं ऐं मरमस्य अवसनाद् विद्यायण वरिन्ताणं रोम सर्व शांतिं कुरु कुरु स्वाहा। ओम ह्रीं श्रीं क्लीं ऐं मरमस्य अवसनाद् विद्यायण वरिन्ताणं रोम सर्व शांतिं कुरु कुरु स्वाहा। ओम ह्रीं श्रीं क्लीं ऐं मरमस्य अवसनाद् विद्यायण वरिन्ताणं रोम सर्व शांतिं कुरु कुरु स्वाहा। ओम ह्रीं श्रीं क्लीं ऐं मरमस्य अवसनाद् विद्यायण वरिन्ताणं रोम सर्व शांतिं कुरु कुरु स्वाहा। ओम ह्रीं श्रीं क्लीं ऐं मरमस्य अवसनाद् विद्यायण वरिन्ताणं रोम सर्व शांतिं कुरु कुरु स्वाहा। ओम ह्रीं श्रीं क्लीं ऐं मरमस्य अवसनाद् विद्यायण वरिन्ताणं रोम सर्व शांतिं कुरु कुरु स्वाहा। ओम ह्रीं श्रीं झीं छीं ग्रों रक्ष रक्त रिष्टमारक मनुष्यनाथाय नमः। ओम ह्रीं श्रीं झीं छीं ग्रों रक्ष रक्त रिष्टमारक मनुष्यनाथाय नमः। ओम ह्रीं श्रीं झीं छीं ग्रों रक्ष रक्त रिष्टमारक मनुष्यनाथाय नमः। ओम ह्रीं श्रीं झीं छीं ग्रों रक्ष रक्त रिष्टमारक मनुष्यनाथाय नमः। ओम ह्रीं श्रीं झीं छीं ग्रों रक्ष रक्त निवारक मनुष्यनाथाय नमः। ओम ह्रीं श्रीं झीं छीं ग्रों रक्ष रक्त निवारक मनुष्यनाथाय नमः। ओम ह्रीं श्रीं झीं छीं ग्रों रक्ष रक्त रिष्टमारक मनुष्यनाथ जिनेन्द्राय नमः। आयुर्वल्ली विलासम सकल सुख फलित रसल्पम धीरम वीरम श्रीम छुत्कीर्तिम सिद्धिम वृद्धिम समृद्धि प्रतोत्तय प्रतापम कांतिम शांति समाधि वृत्तता जगत्मा उत्तमाम शांतिधारा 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 शंभूज का नाम प्रतिपाल का नाम इंद्र समानत। बोधनानां देशस्य राष्ट्रस्य पुरस्य राज्ञः करोतु शांति भगवत जिनेन्द्र, करोतु शांति भगवत जिनेन्द्र, करोतु शांति भगवत जिनेन्द्र। बोलो श्री शांतिनाथ भगवान की जय। 1 2 2.5 2.75 कर दूं, 3 पक्का कर दूं ना सब? कि देखने बस आए तो बता दो, हम देखने बस आए। बात नहीं करो, आंखें बंद करो और संवेद शिखर चल रहे हैं भावों से सब लोग। सभी शांति बनाए रखें, बिल्कुल मुंह से अब कुछ भी नहीं बोले। ओ आज श्री मुनिश्वतनाथ भगवान ने श्री तीर्थराज संवेद शिखर से 20वें तीर्थंकर के रूप में सिद्धत्व को प्राप्त किया था। उनके साथ कोड़ा कोड़ी मुनिराजों ने भी उस टोक से मोक्ष प्राप्त किया है। इतना बोल रहे करते हैं सिद्धालय में विराजमान समस्त सिद्ध परमेष्टियों को और उनके साथ हुए जो मुनिश्वतनाथ भैया कोई बात जिनका कि तीर्थ समय में रामचंद्र जी का भी जन्म हुआ और आज हमारे बीच में जो 51 जिन भगवान विराजमान है भूगर्भ से पूरे दुनिया में एकमात्र मुनिश्वतनाथ भगवान जो चिन्ह के सहित विराजमान है। उठा लो आप लोग मुकुट वाले दोनों लोग, हाँ तीनों मिलकर के आप लोग, हाँ जो दो सदा भाव सहित सिर नाय, कहूँ कांड निर्वाण की भाषा सुगम बनाए, अष्टापद आदि सर स्वामी वाष्य पोज चंपापुर नामी, नेमिनाथ स्वामी गिरनार, बंदो भाव भगति और धार, चरम तिथंकर चरम शरीर, पावापुर स्वामी महावीर, शिखर समेत जिनेश्वर 20, भाव सहित बंदो निसदीस। बलिदत्ता दुर इंदे मुनि सायर दत्त आदि गुण नगरी तारी बर मुनि उड़ कोड़ी, बंदो भाव सहित कर जोड़ी। श्री गिरिनार शिखर विख्यात, कोड़ी बत अरु सोसान, प्रद्युम्न कुमार दोए भाई, अनुरोध आदि नमो तसुपाय। रामचंद्र के सुत देवी, लाल नरेंद्र आदि गुण धीर, 5 कोड़ी मुनि 1000 पावा गिरि बंदो निर्धार। पांडव 3 दबण राजन, 8 कोड़े मुनि मुक्ति पया, श्री सतुंजय के गिर केसी, भाव सहित बंदो निसदे। जे बलवद मुक्ति में गए, 8 कोड़े मुनि और उसमें। श्री गजपंत शिखर सुखसार, तिनके चरण नमो त्योकार। राम हणो सोगे में सुड़े, गव गवाख नील महाने, कोड़ि ज्ञान विमुक्ति पया, तुंगिरी बंदो धरे ध्यान। नंग अनंग कुमार सुजान, 5 कोड़ि अरु अर्ध प्रमाण, मुक्ति गई सोनागर सी, ते बंदो त्यो वनपति। रावण के सुत आदि कुमार, मुक्ति गए रे वाटट सा, कोटि 5 अरु लाख 50, ते बंदो धरि परम उलास। रेवा नदी से तिवर कोट, पश्चिमी दिशा देह जय छो, दोय चकी 10 कामी कुमार, उड़ कोड़े बंदो भवतार। बड़वाणी बड़ नैर सुचैन, दक्षिण दिशा गिरि चुलुतैन, इंद्रजीत और कम्ब चुकण, ते बंदो भव सागर तैन। सवर्ण बद आदि मुनि चार, पावा गिरि वर्ष करे मजा, चील नदी तीर की पार, मुष्टापद मुक्ति मजा, ते बंदो नित सुरत सभा। अचलापुर की दिश ईसा, तहा मेड़ गिरि नाम प्रधान, 3.5 कोड़ि मुनि राय, तिनके चरण नमो चितलाय। स्थल मन ते डिग होय, पश्चिम दिशा कुंत गिरि सोय, कुलभूषण दिश भूषण ना, तिनके चरण करूं प्रणाम। जसरथ राजा के सुत कहे, देश का निंद गिरि नैनानंद, पंच ते बंदो नित धर्म जिया। मथुरापुर पवित्र ओदा, जम्बो स्वामी जी निर्वाण, चरण के बिली पंचमी काल, ते बंदो नित धर्म जिहा। तीन लोक के तीरथ जहाँ नित प्रतिबंधन कीजे तहाँ। मन वच काय सहित सिर नाय बंदन करब भव के गुण गाय। सम्मत 1741 अश्विन सोधी दसवीं सुविशा गुणमाल जय निर्वाण कांड गुणमाल। ध्यान से कोई भी महिलाओं की तरफ आने का प्रभु पाए सिद्धालय को, जो है कपूर उड़ जाता त्यों प्रभु तन भी उड़ जाता। प्रभु संवेदा चल आए निज आत्म ध्यान लगाए, हम भी सुबह अर्घ चढ़ाए ओ मुक्ति रमा को पाए। ओ ह्रीं फागुन कृष्ण द्वादश्यायाम मोक्ष मंगल मंडिताय देवादिदेव श्री मुनिश्वतनाथ जनेन्द्राय अनर्घ पर प्राप्ताय लाडू समर्पयाम ते स्वाहा। नीचे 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 भगवान की जय। सावधान खड़े हो जाए सभी लोग। 9 बार।